चतुर्थस्कन्धः अतः पञ्चमोऽध्यायः फिफ्त् चाप्टर् फ्रम् श्लोका 1 मैत्रेय उवाच भवो भवान्या निधनं प्रजापतेः निधनं प्रजापतेः असत्कृताय अवगम्य नारदात् स्वपार्षदसैन्यं च तदध्वरविभुभिः रुद्रावृतं क्रोधमपारमादधे क्रुद्धस्तु दष्टोष्टपुटः सदुच्यतिः सतां तटित्वन्निसटोग्ररोचिषम् रुद्रस्य हि सोत्थितो हसन् गम्भीरनादो विससर्जतां भुवि ततोऽतिकायस्तनुवास्पृशन् दिवम् सहस्रबाहुर्घनरुक्त्रिसूर्यदृक् ज्वलदग्निमूर्धजः कपालमाली विविधोद्यतायुधः किं करोमीति गृह्णन्तमाह श्रद्धाञ्जलिं भगवान् भूतनाथः रक्षंस यज्ञं जहि मद्भटानाम् त्वम् अग्रणी रुद्रभटांशको मे
आत्यप्त एवं कुपितेन मन्युना तदेव देवं परिचक्रमे विभुम् येनेतदात्मानमसङ्गरं हसा महीयसां तात सहस्रहिष्णुम् स तु रुद्रपार्षदैः वृषं तदद्भिर्जनदत्सु भैरवम् उद्यम्य शूलं जगदन्तकान्तकम् तत्राद्रवद्घोषणभूषणं तर्त्विजो यजमानः सदस्याः सकुभ्युदीच्यां प्रसमीक्ष्य रेणुम् समत्किमेतत्कुत एतत्र जोऽभूत् द्विजाद्विजपत्न्यश्च दद्युः वातानवान्ति न हि सन्ति दस्यवः प्राचीनबर्हिर्जीवति होग्रदण्डः गावो न काल्यन्त इदं कुतो रजो एकोऽधुना किं प्रणयाय कल्पते प्रसूतिनिस्रास्त्रिय उद्विग्नचित्ता ऊचुर्विपाको वृजिनस्यैष तस्य यत्पश्यन्तीनां दुहित्रीणां प्रजेशः
सुतां सतीमवद अध्यावनागा यस्वन्तकाले युक्तजटाकलापः शूलसूच्यर्पितदिग्गजेन्द्रः नृत्यत्युदितास्त्रदोर्ध्वजात् उच्चाटहासस्तनयित्नु भिन्नदिक् अमर्षयित्वा तमसह्य तेजसम् अन्यप्लुतं दुर्विषहं तु कुत्या करालदंश्राभिरुदस्तभागनम् स्वस्ति किं कोपयतो विधातुः बह्वेवमुद्विग्नदृशोच्यमाने जनेन दक्षस्य मुहुर्महात्मनः उत्पेतुरुत्पाततमासहस्रशो भयावहादिविभूमौ च पर्यक् रुद्रानुचरैर्मखोमः नानायुधैर्वामनकैरुदायुधैः शृङ्गैर्विशङ्गैर्मकरोदराननैः पर्याद्रवद्भिर्विदुरान्वरुध्यत केचिद्वभञ्जुः प्राग्वंशम्
शालां तथा परे पद आग्नेत्रशालां च तद्विहारं महानसम् पात्राणि नाशयन् इन्द्रेषु अमूत्रयन् केचित् विदुः वेदि मेखलाः अबादन्त मुनीनन्य एके पत्नीरतर्जयन् अपरे च गृहुर्देवान् प्रत्यासन्नान् पलायितान् बन्धमणिमान् वीरभद्र प्रजापतिम् कण्डीशः पूषणं देवम् भगं नन्दीश्वरो गृहीत सर्व एवर्पिजो दृष्ट्वा सदस्यासदिवौकसः तैरर्ध्यमाणान् सुभृशम् द्राववर्णैकधाद्रवन् जुह्वदस्रुवहस्तस्य श्रूणि भगवान् भवः भृगोर्लुलुञ्जे सदसि यो हसंश्वस्तु दर्शयन् भगस्य नेत्रे भगवान्
पात्रितस्य रुषा भुवि विद्यहार सदस्तोक्ष्णा यशपन्तम् असूसुचत् कृष्णः चापातयद्धन्तान् आलिङ्गस्य यथा बलः सत्यमाने गरिमणि यो हसद्दर्शयन्दतः आक्रम्योरसि दक्षस्य हितधारेण हेतिना हिन्दन्नपि तदुद्धर्तुम् नाशक्नोत्रयम्बकस्तदा शस्त्रेरस्त्रान्वितैरेवम् अनिर्भिन्नत्वसंहरः स्वयं परमापन्नः यद्यो पशुपतिश्चिरम् दृष्ट्वा संख्यपनं योगम् पशूनां सपतिर्मखे यजमान पशुकस्य आयातेनाहरच्छिरः साधुवादस्तदा तेषाम् कर्म तत्तस्य शंसताम् भूतप्रेतपिशाचानाम् अन्येषां तद्विपर्ययः वै तच्छिरस्तस्मिन् दक्षिणाग्नौ अमर्षितः तद्धेव यदनं दद्वा
प्रातिष्ठत्कुह्यकालयम्